इदानीं धन्यवादसमर्पणं कर्तुं गीता संस्कृत द्वितीयस्तरस्य ज्योत्स्ना महोदयाम् आह्वयामि। धन्यवादः हरिमहोदय। किं मन्यसे? सर्वैः अद्भुतप्रस्तुतिः आसीत् किम्? स्कन्दस्य वर्णगीतं, प्रहेलिकाः, गीतानि, सुभाषितानि, श्लोकानि, वैदेही भगिन्याः नाट्यप्रदर्शन सर्वम् अभिनन्दनानि अर्हनीयम्। किम्? सर्वेभ्यः भागिभ्यः अभिनन्दनानि। गीता संस्कृत पाठशालायाः छात्रः इति नाम्ना अहम् एतत् अवसरं स्वीकृत्य गीता संस्कृत पाठशालायाः पक्षतः सर्वेभ्यः शिक्षकेभ्यः अर्थात् सूर्यकुमारी महोदय, शोभा महोदय, सुजाता महोदय, नंदना महोदय, कल्पना महोदय, रविकुमारः महोदयः, अन्तिमः किन्तु न न्यूनतमः मम प्रिय उत्तम आचार्यः श्री रघुवर्म महोदयः, शिक्षिकाः यः भक्तिगीतं वेदसार शिवस्तोत्रं गायन्ति तेभ्यः, छात्रेभ्यः, कार्यकर्तृभ्यः मम धन्यवादाः। आदौ पूजाकार्यक्रमः कृतवन्तौ, आशीर्वादं दत्तवन्तौ संस्कृतसोदराभ्यां धन्यवादान् प्रकटीकरोमि। यद्यपि प्रायः महोदयः कदापि न इच्छति, तथापि अहं कानिचन मत् वचनानि वक्तुमिच्छामि। अस्माकं विद्यालयप्रबन्धकः श्री रघुवर्म महोदयाय धन्यवादं दत्वा आरम्भं कर्तुम् इच्छामि। सः अतीव महान् समर्थक आचार्यः अस्ति। यः कस्यचित् उत्तमः आचार्यः भवितुम् अर्हति, सः रघुवर्म महोदयः एव स्म। क्षान्तिमत् सः छात्राणां शिक्षण अनुभवं मनोहरं सुनृतं च करोति। तेषाम् अचञ्चलसमर्थनः अस्माकं विकासे महत्त्वपूर्णम् अस्ति। अत्र उपस्थिताः अतिथिभ्यः अहं पाठशालायार्थेन प्रशंसाम् अभिव्यक्तुम् इच्छामि, ये स्वव्यस्तकार्यक्रमेभ्यः समयं गृहीत्वा स्वस्य उपतिष्ठन्ति अस्य अवसरस्य शोभां कृतवन्तः। भवतः उपस्थिति अस्मिन् आयोजने अधिकं विशेषं शोभनं च कृतम्। भवद्भ्यः सर्वेभ्यः विशेष हृदयपूर्वक धन्यवादान् समर्पयितुम् इच्छामि। अन्ते अहं भवद्भ्यः मम सहपाठिनां मित्राणां च प्रत्येकं धन्यवादं दातुम् इच्छामि, यत् एतस्य आयोजनस्य भव्यं सफलतां प्राप्तुं भवतः समर्थनस्य सहभागितायाः च कृते। भवतः योगदानं न अप्रत्यक्षं गतम्। भवता कृतस्य सर्वस्य कृते अभिनन्दनानि, धन्यवादाः। उपसंहारे अहं वक्तुमिच्छामि यत् भवतां प्रत्येकस्य समर्थनं परिश्रमं च विना एषः आयोजनः सम्भवः न स्यात्। गीता संस्कृत पाठशालायाः एकैकछात्रात् समुद्दिश्य अहं भवद्भ्यः सर्वेभ्यः हार्दिकं साञ्जलिपूर्वक धन्यवादान् समर्पयामि। धन्यवादाः। हरि ओम्। हरिः ओम्। धन्यवादाः ज्योत्स्ना महोदये। Thanks to one and all. It is a Sunday. I know all of us have things to do, but still you all found time to join in this event. Bless us all and be blessed. Dhanyavadah. कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः
माते संगोस्त्व कर्मणि कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये. So thank you all. It is a great blessing to be able to learn Sanskritam, to be able to learn and understand Bhagavad Gita in Sanskritam. So we're all really blessed. Before we conclude with Shanti Mantra, let us take a picture. So all of you, let us give a couple of minutes. Let everyone please switch on your video. Everybody. I request everyone, please switch on the video for a couple of minutes. We'll take a picture. Group picture. Everyone present here. Please switch on your video. Everyone, please switch on your video. And let that happiness come out of you. So, happy? Ekam? Dve? Trini? अस्तु. धन्यवादः महोदय. धन्यवादाः. शान्ति मन्त्रेण विरमामहे. And before we chant Shanti Mantra, I have a request to one and all. It is a great blessing and pleasure to be able to learn Sanskritam and Bhagavad Gita. It is even a greater blessing when we share this pleasure, this joy with one and all. So please share this with all your friends and families. Let more people learn Sanskritam. Let more people understand Bhagavad Gita. Let everyone be blessed and let everyone be peaceful and happy. Our Shanti mantras always end with Om Shanti Shanti Shanti. Shanti not just for me, not just for my family, not just for my country, for humanity, for the entire Vishwa Shanti. Bhagavad Gita's single motto is Jagat Kalyanam. Bhagavan Krishna is Jagat Guru. So it is not about any particular country, religion, or group. It is for Jagat. So we should share our pleasure, happiness with everybody. So please share this and motivate people to learn Sanskritam and get the bliss and joy that we are having. Bhavet Shubham Mangalam Shanti Mantrena Viramamahi. Idanim Shanti Mantram Vaktum Bhargavim Ahvayami. हरि ओम नमस्कारः मम नाम भार्गवी. हरि ओम नमस्कारः मम नाम हरिणी. अहं शान्तिमन्त्रं वदामि. स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः. गोब्राह्मणेभ्यः शुभमस्तु नित्यं. लोकाः समस्ताः सुखिनो भवन्तु. ओम शांति शांति शांति. धन्यवादः. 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 शुभं भूयात्. धन्यवादः. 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 पुनः धन्यवादः.
ధన్యవాదాः మహోదయ. ధన్యవాదः పునర్మిలామः. ధన్యవాదాలు. ధన్యవాదాలు మహోదయ. ధన్యవాదాలు. ధన్యవాదాः. ధార్మిక ధన్యవాదే మహోదయ. ధన్యవాదాలు. ధన్యవాదాలు. ధన్యవాదాः మహోదయ. సమ్యక్ अस्ति. ధన్యవాదాలు సార్. ధన్యవాదः మహోదయ. ధన్యవాదాः శివాని. ఉత్తమం.